श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। श्रीनारायणकवचम्। राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियम् भगवंस्तन्ममाख्याहि वर्मनारायणात्मकम् यथा तथा येन शत्रून् येन गुप्तो जयन्मृदे। श्रीशुक उवाच वृतः पुरोहितस्त्वाश्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माः तदिहैकमना शृणु। विश्वरूप उवाच दौदाङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाक्यदशुचिः नारायणमयं वर्म सन्नह्येत् भय आगते पादयोर्जानुनोरूर्वोः उदरे हृद्यतोरसि मुखे शिरस्यानुपूर्व्याद् ओङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमतापि वा करन्यासं ततः कुर्याद् द्वादशाक्षरविद्यया प्रणवादियकारान्तम् अङ्गुल्यङ्गुष्टपर्वसु न्यसेद्हृदय ओङ्कारं विकारमणमूर्धनि शकारं तु भ्रुवोर्मध्ये नकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्ज्यान् नकारं सर्वसन्दिशु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्भुतः सविसर्गं पठन्तं तत् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इति ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेद् ध्येयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिम् इमं मन्त्रमुदाहरेत्। ॐ हरेर्विदद्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पदकेन्द्रपृष्ठे दरारिचर्मासि गदेषु चापपाशान् ददानो अष्टगुणोऽष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिः यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावडुवामनो व्यात् त्रिविक्रमः केवतु विश्वरूपः दुर्गेष्वठव्याजिमुखादिषुः प्रभुः पायान् नृसिंहोऽसुरयूतपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतंश्च गर्भाः रक्षत्वसौमाध्वनियज्ञकल्पः स्वदं श्रयोन्नीतधरो वराहः रामोद्रिकूटेष्वतविप्रवासे सलक्ष्मणो व्यात् वरदाग्रजोऽस्मान् मामुग्रधर्मात् प्रमादान् नारायणः पादो नरश्च हासात् दत्तस्त्वयोगादतयोगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारोऽवतु कामदेवात् हयशीर्षा मां पतिदेवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरेर्मां निरयादशेषात् धन्वन्तरेर्भगवान् पात्वपत्याद् द्वन्द्वाद्भयादृषभो निर्जितात्मा यज्ञश्च लोकादवदाज्जनान्ताद् बलो गणात् क्रोधवशादहीन्द्रः
द्वैपायनो भगवानप्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किक्कले कालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गतया प्रातरव्याद् गोविन्द आसङ्गवमातवेणुः नारायणः प्राह्न उदात्तशक्तिः मध्यं दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रदन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीतये कोवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसि धरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलदिग्मनेमि भ्रमत्समन्ताद् भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरिसैन्यमाशु कक्षं यथा वातसको हुताशः गदेशनिष्पर्शनविस्फुलिङ्गे निष्पिण्ड्य जितप्रियासि कूष्माण्डवैनायक यक्षरक्षो भूतग्रहांश्चूर्णयारीन् त्वं यातु धानप्रमतप्रेतमातृपिशाच विप्रग्रहघोरदृष्टीन् दरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वं दिग्मधारासि वरारिसैन्यम् ईशप्रयुक्तो मम चिन्धि चक्षुंषि चर्मञ्छतचन्द्रछादय द्विषामगोनां हर पापचक्षुषां यन्नो भयं ग्रहेभ्योऽभूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्योऽम्होभ्य एव वा सर्वान् एतानि भगवन् नामरूपास्त्रकीर्तनात् प्रयान्तु संक्षयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभश्चन्दोमयः प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्सेनस्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानि नः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यतैकात्म्यानुभावानां विकल्परहितस्वयं भूषणायुधलिङ्गाख्यः दत्ते शक्ति स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैस्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षुर्द्वमदः समन्तात् अन्तर्बहिर्भगवान् नारसिंहः प्रहाभयन् लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः महवन्निदमाख्यातं वर्मनारायणात्मकं विजेस्यस्यञ्जसायेन दंशितोऽसुरयूतपान् एतद्धारयमानस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो
व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जगौ समरुदन्वने तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिः वृतो यत्र द्विजक्षयः गगनात् न्यपतत् सद्यः स विमानो ह्यवाक्षिराः स वालकिल्यवचनाद् अस्तीन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा दामस्वमन्वगात् श्रीशुक उवाच य इदं शृणुयात्काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपात् चतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृदे सुरान् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे नारायणवर्मकथनं नाम अष्टमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः।